सिद्धार्थ सिद्ध संकल्प सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः ओजस्तेजो विजितप्रकाशात्मा प्रतापनः रुद्रस्रष्टाक्षरो मन्त्रश्चन्द्रांशो भास्करद्युतिः अमृतांशो भवो भानु शशबिन्दुस्वरेश्वरः औषधम् जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिवर्तिमावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रयुगन्तयुध इष्टो विशिष्टशिष्टे च शिखण्डी नभुषो वृषः